बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तन्वाशं तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः। पुरुषं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमना असत। अधियवोचदधिवक्ता प्रथमो दैव्यो भिखक अहिश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनगं हृदरा अभितो दिक्षु श्रिताः सहस्रशो वैखागंहेड इमहे। असौजो वसर्पति नीलग्रीवो विरहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे। अथो ये अस्य सतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम जाश्च देहस्त इखवः पराता भगवो वप विजयन्धनः कपर्दिनो भिषल्यो बाणवा उत अनेशन्नस्य जाइखव आभुरस्य निखङ्गधिः। जाते हेतिरमीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् प्रीणक्तु विश्वतः। अधो ज इघुधिस्तवारे असमन्निहेहितम्। अवतय धनुष्ट्वगं सहस्राक्षशते खुदे निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान्नुद्रभामिनो वहीरे हविखमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये। नमो नमो वृक्षेभ्यो। हरिकेशेभ्यः पशूनां पतये नमो नमः षष्पिञ्जराय पिखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निहङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इगुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो घृतसेभ्यो घृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च। पुष्पारेभ्यश्च वो नमो नमो निखारेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वानिभ्यो मृगायुभ्यश्च वो नमो नमः श्वभ्यः श्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युपकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीढुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरखीयसे च नमो गृह्याय च सवृधे च नमो घ्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शीघ्राय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुधन्याय च नमः सौभ्याय च प्रतिसर्ज्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वरजाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय चाशुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः। शक्याय च फेन्याय च नमः। सीकत्याय च प्रवाह्याय च नमः। किगुंशीलाय च क्षयणाय च नमः। कपर्दिने च पुलस्ताये च नमः। इरिण्याय च प्रपथ्याय च नमो। व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो। हृदयाय च निवेख्याय च नमः। काट्याय च गह्वरेष्ठाय च नमः। शुष्क्याय च हरिद्याय च नमः। पागुंसव्याय च रजस्याय च नमो। लोप्याय चोलप्याय च नमः। उर्व्याय च सूर्व्याय च नमः। पर्णाय च पर्णशदाय च नमः। उद्गुर्माणाय च विघ्नते च नमः। आखिदते च प्रखिदते च नमः। एखुकृतभ्यो धनुष्कृतभ्यश्च वो नमो नमो वः। किरीकेभ्यो देवानागं हृदयेभ्यो नमो। विचिनवत्केभ्यो नमो। भिक्षणवत्केभ्यो नमः। आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीलालोहिता आसां प्रजानां मेघां पशूनां माभ्येर्मारुङ्मोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महेमतीः। यथा शमसद्विपदे च दुःखपदे विषवं पुष्टं ग्रामे अस्मिन्नानातुरम् जाते रुद्रशिवात्तनोः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतुर्वृणक्तु परित्वेखस्य दुर्मातृराघायोः अवस्थिरा मघवद्भ्यस्तनुक्वमीध्वस्तोकायतनयाय मृडां मीढुष्टमशिवतमा शिवो नः सुमना भव। परमे वृक्ष आयुधन्निधाय कृतिं वसानः आचर पिनाकं बिभ्रदागहि भिगिरिद्रविलोहिता नमस्ते अस्तु भगवः। जासे सहस्रगं हेतायो न्यमसमन्निवपन्तुताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् तेखागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधितेखागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाद्दिवगुं रुद्रा उपश्रिताः तेखागुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे खुशकपिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कवर्दिनः। एकगुंसहस्रयोजने वधन्वानि तन्मसि जे पथां पथि रक्षयैलवृदा आयुजुधाः एकगुंसहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिणः एकगुंसहस्रयोजने वधन्वानि तन्मसि जेने खुविविध्यन्ति पात्रे खुपिबतो जनान्न एकगुंसहस्रयोजने वधन्वानि तन्मसि ज एतावन्तश्च भूया गुंसश्च दिशो रुद्राभितस्थिरे एकगुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखां वरखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोर्धीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिखमो जश्चनो द्वेष्टितमेकाञ्जम्बे ददमः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखां वातैखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिखमो जश्चनो द्वेष्टितमेखाञ्जम्भे ददमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नामिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिखमो जश्चनो द्वेष्टितमेखाञ्जम्भे ददमः हरिः ॐ स्वः भुवः भूः।